श्री स्वामी समर्थ. जय जय स्वामी समर्थ. नवरात्रीमध्ये रोज दुर्गा गायत्री मंत्राचं पठण श्रवण अवश्य करा. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्. ओम गिरिजाय च विद्महे शिवप्रियाय च धीमहि तन्नो दुर्गा प्रचोदयात्.
ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्।
ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्।
ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्। ॐ गिरिजायै च विद्महे शिवप्रियायै च धीमहि तन्नः दुर्गा प्रचोदयात्।